ओम अथ ब्रह्मविद्योपनिषद। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहे तेजस्विनावधीतमस्तु मा विद्विषावहे। ओम शांति शांति शांति। अथ ब्रह्मविद्योपनिषदुच्यते। प्रसादात् ब्रह्मणस्तस्य विष्णोरद्भुतकर्मणः रहस्यं ब्रह्मविद्याया ध्रुवाग्नि सम्प्रचक्षते। ओमित्येकाक्षरं ब्रह्म यदुक्तं ब्रह्म वादिभिः शरीरं तस्य वक्ष्यामि स्थानं कालत्रयं तथा। तत्र देवास्त्रयः प्रोक्ता लोका वेदास्त्रयो अग्न्यः तिस्रो मात्रार्धमात्रा च त्रयक्षरस्य शिवस्य तु ऋग्वेदो गार्हपत्यं च पृथिवी ब्रह्म एव च आकारस्य शरीरं तु व्याख्यातं ब्रह्मवादिभिः। यजुर्वेदो अन्तरिक्षं च दक्षिणाग्निस्तथैव च विष्णुश्च भगवान् देव उकारः परिकीर्तितः। सामवेदस्तथा द्यौश्चाहवनीयस्तथैव च ईश्वरः परमो देवो मकारः परिकीर्तितः। सूर्यमण्डलमध्ये अथ यकारः शङ्खमध्यगा उकारश्चन्द्रशङ्कास्तस्य मध्ये व्यवस्थितः। मकारस्त्वग्निशङ्काशो विधूमो विद्युतोपमः तिस्रो मात्रास्तथा ज्ञेयाः सूर्याग्निरूपिणः। शिखा तु दीपशङ्काशा तस्मिन्नुपरिवर्तते अर्धमात्रा तथा ज्ञेया प्रणवस्योपरि स्थिता। पद्मसूत्रनिभा सूक्ष्मा शिखा सा दृश्यते परा सा नाडी सूर्यसङ्काशा सूर्यं भित्त्वा तथा परा द्विसप्तति सहस्राणि नाडीं भित्त्वा च मूर्धनि वरदः सर्वभूतानां सर्वं व्याप्येव तिष्ठति। कांस्यघण्टानिनादस्तु यथा लीयति शान्तये ओंकारस्तु तथा युज्यः शान्तये सर्वमिच्छता। यस्मिन् विलीयते शब्दस्तत्परं ब्रह्म गीयते ध्येयं हि लीयते ब्रह्म सो अमृतत्वाय कल्पते। वायुस्तेजस्तथाकाशस्त्रिविधो जीवसंज्ञकः सजीवः प्राण इत्युक्तो बालाग्रशतकल्पितः। नाभिस्थाने स्थितं विश्वं
शुद्धतत्त्वं सुनिर्मलम् आदित्यमिव दीप्यन्तं रश्मिभिश्चाखिलं शिवं सकारं च हकारं च जीवो जपति सर्वदा नाभिरन्ध्राद् निष्क्रान्तं व्याप्तिवर्जितं तेनेदं निष्कलं विद्यात् क्षीरात् सर्पिर्यथा तथा कारणेनात्मना युक्तः प्राणायामैश्च पंचभिः चतुष्कला समायुक्तो भ्राम्यते च हृदि स्थितः गोलकस्तु यदा यदा देहे क्षीरदण्डेन वा आहता एतस्मिन् वसते शीघ्रं विश्रान्तं महाखगः यावन्निश्वसितो जीवस्तावन्निष्कलतां गतः नभस्तं निष्कलं ध्यात्वा मुच्यते भवबन्धनात् अनाहत ध्वनियुतं हंसं यो वेद हृदतं स्वप्रकाशचिदानन्दं सहंसम् इति गीयते रेचकं पूरकं मुक्त्वा कुम्भकेन स्थितः शुधि नाभिकन्दे समौ कृत्वा प्राणापानौ समाहितः मस्तकस्था मृतास्वादं पीत्वा ध्यानेन सादरं दीपाकारं महादेवं ज्वलन्तं नाभिमध्यमे अविसिच्या मृतेनैव हंसेति यो जपेत् जरामरणरोगादिन तस्य भुवि विद्यते एवं दिने दिने कुर्यादरिमादिविभूयते ईश्वरत्वमवाप्नोति सदाभ्यासरतः पुमान् बहवो नैकमार्गेण प्राप्ता नियत्वमागताः हंसविद्यामृते लोके नास्ति नित्यत्व साधनं यो ददाति महाविद्यां हंसाख्यां पारमेश्वरीं तस्य दास्यं सदा कुर्यात् प्रज्ञया परया सह शुभं वा अशुभं मन्यदा यदुक्तं गुरुणा भुवि तत्कुर्याद्विचारेण शिष्यः सन्तोषसंयुतः हंसविद्यामिमां लब्ध्वा गुरुशुश्रूषया नरः आत्मानमात्मना साक्षात् ब्रह्मबुद्धवा सुनिश्चलं देहजात्यादि सम्बन्धान् वर्णाश्रम समन्वितान् वेदशास्त्राणि चान्यानि पदपांसुमिव त्यजेत् गुरुभक्तिं सदा कुर्यात् श्रेयसे भूयसे नरः गुरुरेव हरिः साक्षान्नान्य इत्यब्रवीच्छ्रुतिः श्रुत्वा यदुक्तं परमार्थमेव तत्संशयो नात्र ततः समस्तं श्रुत्या विरोधेन भवेत् प्रमाणं भवेदनर्थाय विना प्रमाणम् देहस्थः सकलो गेयो निष्कलो देहवर्जितः आप्तोपदेशगम्यो असौ सर्वतः समवस्थितः हंसेति यो ब्रूयाद्यंसो ब्रह्मा हरिः शिवः गुरुवक्त्रात्तु लभ्येत प्रत्यक्षं सर्वतोमुखं तिलेषु च यथा तैलं पुष्पे गन्ध इवाश्रितः पुरुषस्य शरीरे अस्मिन्स
बाह्याभ्यन्तरे तथा उल्काहस्तो यथा लोके द्रव्यमालोक्यतां त्यजेत् ज्ञानेन ज्ञेयमालोक्य पश्चात् ज्ञानं परित्यजेत् पुष्प पुष्पवत् सकलं विद्या विद्याद् गन्धस्तस्य तु निष्कलः वृक्षस्तु सकलं विद्याक्षाया तस्य तु निष्कलः सकलो भावः सर्वत्रैव व्यवस्थितः उपायः सकलस् तददुपेयश्चैव निष्कलः सकले सकलो भावो निष्कलस्तथा एकमात्रो द्विमात्रस्य त्रिमात्रश्चैव भेदतः अर्धमात्रा परागेया तत ऊर्ध्वं परत्परं पंचधा पंचदैवत्यं सकलं परिपठ्यते ब्रह्मणो हृदयस्थानं कंठे विष्णुः समाश्रितः तालुमध्ये स्थितो रुद्रो ललाटस्थो महेश्वरः नासाग्रे अच्युतं विद्या तस्यांते तु परं पदं परत्वात्तु परं नास्तीत्येवं शास्त्रस्य निर्णयः देहातीतं तु तं विद्यान्नासाग्रे द्वादशाङ्गुलं तदन्तं तं विजानीयात् तत्रस्थो व्यापयेत् प्रभु मनो अप्यन्यत्र निक्षिप्तं चक्षुरन्यत्र पातितं तथापि योगिनां योगो ह्यविच्छिन्नः प्रवर्तते एतत्तु परमं गुह्यमेतत्तु परमं शुभं नातः परतरं किञ्चिन्नातः परतरं शुभं शुद्धज्ञानामृतं प्राप्य परमाक्षरनिर्णयं दुह्यतं गोप्यं ग्रहणीयं प्रयत्नतः न पुत्राय प्रदातव्यं न शिष्याय कदाचन गुरुदेवाय भक्ताय नित्यं परिभक्ताय च भक्तिपराय च गुरुदेवाय भक्ताय नित्यं भक्तिपराय च प्रदातव्यमिदं शास्त्रं नेतरेभ्यः प्रदापयेत् दाता अस्य नरकं याति सिद्ध्यते न कदाचन गृहस्थी ब्रह्मचारी वा वानप्रस्थो अथ भिक्षुकः यत्र तत्र स्थितो ज्ञानी परमाक्षरवित् सदा विषयासक्तो याति देहान्तरे शुभं ज्ञानादेवास्य शास्त्रस्य सर्वावस्थो अपि मानवः ब्रह्महत्याश्वमेधादि पुण्यपापैर्न लिप्यते चोदको बोधकश्चैव मोक्षदस्य परः स्मृतः इत्येषां त्रिविधो गेय आचार्यस्तु महीतले चोदको दर्शयेन्मार्गं बोधकः स्थानमाचरेत् मोक्षदस्तु परं तत्त्वं यज्ञात्वा परमश्रुते प्रत्यक्ष यजनं देहे संक्षेपाक्षणु गौतम तेनेष्ट्वा स नरो याति शाश्वतं परमव्ययम् स्वयमेव तु संपश्येद्देहे बिन्दुं च निष्कलम् अयने द्वे च विश्वे सदा पश्यन्ति मार्गवित् कृत्वा यामं पुरा वत्स रेचपूरककुम्भकान् पूर्वं चोभयमुच्चार्य अर्चयेत्तु यथाक्रमं नमस्कारेण योगेन मुद्रयारभ्य चार्चयेत् सूर्यस्य ग्रहणं वत्स प्रत्यक्ष यजनं स्मृतं ज्ञानात् सायुज्य मे भोक्तं तोयं यथा तथा एते गुणाः प्रवर्तन्ते योगाभ्यास कृतश्रमैः
तस्माद्योगं समादाय सर्व दुःख बहिष्कृतः योगध्यानं सदा कृत्वा ज्ञानं तन्मयतां व्रजेत् ज्ञानात् स्वरूपं परमं हंसमन्त्रं समुच्चरेत् प्राणिनां देहमध्ये तु स्थितो हंसः सदा सदा अच्युतः हंसम् एव परं सत्यं हंसम् एव तु शक्तिकम् हंसम् एव परं वाक्यं हंसम् एव तु वैदिकम् हंसम् एव परो रुद्रो हंसम् एव परात् परं सर्वदेवस्य मध्यस्थो हंसम् एव महेश्वरः पृथिव्यादि दिशिवान्तं तु आकाराद्याश्च वर्णकाः कूटान्ता हंस एव स्यान्मात्रकेति व्यवस्थिताः मात्रका रहितं मन्त्रमादिशन्ते न कुत्रचित् हंस ज्योतिर्नूपभ्यं देवमध्ये व्यवस्थितं दक्षिणामुखमाश्रित्य ज्ञानमुद्रां प्रकल्पयेत् सदा समाधिं कुर्वीत हंसमन्त्र मनुस्मरन् निर्मलस्फटिकाकारं दिव्यरूपमनुत्तमम् मध्यदेशे परमहंसं ज्ञानमुद्रात्मरूपकं प्राणो अपानः समानश्चोदानव्यानौ च वायवः पञ्चकर्मेन्द्रियैर्युक्ताः क्रियाशक्तिबलोद्यताः नागः कूर्मश्च क्रकरो देवदत्तो धनञ्जयः पञ्चज्ञानेन्द्रियैर्युक्ता ज्ञानशक्तिबलोद्यताः पावकः शक्तिमध्ये तु नाभिचक्रे स्थितः बन्धमुद्रा कृता येन नासाग्रे तु सलोचने आकारे बहि अकारे बहिनृत्याहुरुकारे हृदि संस्थिता मकारे च भ्रुवोर्मध्ये प्राणशक्त्या प्रबोधयेत् ब्रह्मग्रन्थिर्कारे च विष्णुग्रन्थिर्हृदि स्थितः रुद्रग्रन्थिर्भ्रुवोर्मध्ये विद्यते अक्षरवायुना अकारे संस्थितो ब्रह्मा उकारे विष्णुरास्थितः मकारे संस्थितो रुद्रस्ततो ततो अस्यान्तः परात्परः कंठं संकुच्य नाड्यादौ स्तम्भिते येन शक्तितः रशनां पीडयमानेयं षोडशी बोर्धोगामिनी त्रिकूटं त्रिबुधा चैव गोलाखं निखरं तथा त्रिशंख वज्रमोंकार मूर्ध्वनालं भ्रुवोर्मुखं कुण्डलीं चालयन् प्राणान् भेदयन् शशिमण्डलं साधयन् ब्रजकुम्भानि नवद्वाराणि बन्धयेत् सुमनः पवनारूढः सरागो निर्गुणस्तथा ब्रह्मस्थाने तु नादः स्याक्षं किन्यमृतवर्षिणि षट्चक्रकमण्डलोद्धारं ज्ञानदीपं प्रकाशयेत् दृश्यन्तं दिव्यरूपेण सर्वव्यापी निरञ्जनः हंस हंस वदेद्वाक्यं प्राणिनां देहमाश्रितः स प्राणापानयोर्ग्रन्थिर्जपेत्यभिधीयते सहस्रमेकं द्वयुतं षट्शतं चैव सर्वदा उच्चरन् पठितो हंसः सोऽहमित्यभिधीयते पूर्वभागे ह्यधोलिङ्गं शिखिन्या चैव पश्चिमं ज्योतिर्लिङ्गं भ्रुवोर्मध्ये नित्यं ध्यायेत् सदा यतिः अच्छितो अहम चिन्त्यो अहम तर्क्यो अहमजो अस्म्यहम् अव्रणो अहम कायो अहमंगो अस्मि भयो अस्म्यहम् अशब्दो
अहम रूपो अहम स्पर्शो अहम रूपो अहम स्पर्शो अस अस्मह्यम अस्मह्यम द्वयः अरस अरशो अहम गंधो अहम नादि निद नादिरमृतो अस्म्यहम् अक्षयो अहम लिंगो अहम अजरो अस्मय कलो अस्मय कलो अस्म्यहम् अप्राणो अहम मूको अहम चिन्त्यो अस्म्य क्रतो अस्म्यहम् अंतर्याम्यहम ग्राह्यो अनिर्देश्यो अहम लक्षणः अगोत्रो अहम गोत्रो अहम चक्षुष्को अस्म्य वागहम् अदृश्यो अहम वर्णो अहम खंडो अस्म्यः अद्भुतम् अद्भुतः अश्रुतो अहम दृष्टो अहमन्वेष्टव्यो अमरो अस्म्यहम् अवायुर अवायुरप्यनाकाशो तेजस्को अव्यभिचार्यहम् अमतो अहम जातो अहमति सूक्ष्मो अविकार्यहम् अरजस्को अतमस्को अहम सत्तो अस्मि गुणो अस्म्यहम् अमायो अनुभवात्मा मनन्यो अविषयो अस्म्यहम् अद्वैतो अहम पूर्णो अहम बाह्यो अहमनन्तरः अद्वैतो अहम पूर्णो अहम बाह्यो अहमनन्तरः अश्रोत्रो अहम दीर्घो अहम व्यक्तो अहम नामयः अद्वयानंद विज्ञान घनो अस्म्यहम विक्रियः अनिच्छो अहम लेपो अहम कर्तास्म्यहम द्वयः अविद्याकारहीनो अहम वाङ् मनसगोचरः अनल्पो अहम शोको अहम विकल्पो अस्म्य विज्वलन आदिमध्यांतहीनो अहमाकाश सदृशो अस्म्यहम् आत्मचैतन्य रूपो महिमानंद चिद्वनः आनंदामृत रूपो अहमात्म संस्थो अहमन्तरः आत्मकामो अहम काशात् परमात्मेश्वरो अस्म्यहम् ईशानो अस्म्यहम् मीडयो अहम हमुत्तम पुरुषः उत्कृष्टो उत्कृष्टो अहमोए दृष्टा अहमुत्तरतो अस्म्यहम् केवलो अहम कवि कर्माध्यक्षो अहम करणाधिपः गुहाशयो अहम गोप्ताहम चक्षुरस्म्यहम् चिदानंदो अस्म्यहम् चेता चिन्मयोस्मयम् ज्योतिर्मयो अस्म्यहम् ज्याया
ज्यायान् ज्योतिषां ज्योतिरस्म्यहम् तमसः साक्ष्यं तुर्यो अहं तमसः परः दिव्यो देवो अस्मि दुर्दर्शो दुष्टाध्यायो ध्रुवो अस्म्यहम् नित्यो अहं निर्वद्यो अहं निष्क्रियो अस्मि निरञ्जनः निर्मलो निर्विकल्पो अहं निराख्यातो अस्मि निश्चलः निर्विकारो नित्यपूतो निर्गुणो निष्प्रहो प्रहो अस्म्यहम् निरिन्द्रियो नियन्ताहं निरपेक्षो अस्मि निष्कलः पुरुषः परमात्माहं पुराणः परमो अस्म्यहं परावरो अस्म्यहं प्राज्ञः प्रपञ्चो पशमो अस्म्यहं परामृतो अस्म्यहं पूर्णः प्रभुरस्मि पुरातनः पूर्णानन्दैकबोधो अहं प्रत्यगेकरसो अस्म्यहं प्रज्ञातो अहं प्रशान्तो अहं प्रकाशः परमेश्वरः एकधा चिन्त्य मानो अहं द्वैताद्वैतविलक्षणः बुद्धो अहं भूतपालो अहं भावरूपो भगवान् अहम् महादेवो महानस्मि महागेयो महेश्वरः विमुक्तो अहं विभुरहं वरेण्यो व्यापको अस्म्यहं वैश्वानरो वासुदेवो चक्षुरस्म्यहं विश्वाधिको अहं विशदो विश्वक्रदस्म्यहं शुद्धो अस्मि शुक्रः शान्तो अस्मि शाश्वतो अस्मि शिवो अस्म्यहं सर्वभूतान्तरात्मा माहम अस्मि सनातनः अहं शक्रद्विभातो अस्मि स्वे महिम्नि सदा स्थितः सर्वान्तरः स्वयं ज्योतिः सर्वाधिपतिरस्म्यहं सर्वभूतादिवासो अहं सर्वव्यापी स्वराडयम् समस्त साक्षी सर्वात्मा सर्वभूतगुहाशयः सर्वेन्द्रियगुणाभासः सर्वेन्द्रियविवर्जितः स्थानत्रय व्यतीतो अहं सर्वानुग्राह्यको अस्म्यहं सच्चिदानन्दपूर्णात्मा प्रेमास्पदो अस्म्यहं सच्चिदानन्दमात्रो अहं स्वप्रकाशो अस्मि चिद्घनः सत्त्व स्वरूप सन्मात्र सिद्धि सर्वात्मको अस्म्यहं सर्वाधिष्ठान सन्मात्रः सर्वबन्ध हरो अस्म्यहं सर्वग्रासो अस्म्यहं सर्वद्रष्टा सर्वानुभूरहम् एवं यो वेद तत्त्वेन स वै पुरुष उच्यते इत्युपनिषद। ॐ सहना भवतु सहनौ भुनक्तु सह बीजं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः इति ब्रह्मविद्योपनिषत् समाप्ता।